भगवद्गीता। ओम श्री परमात्मने नमः। अथ पंचमोऽध्यायः कर्म संन्यास योगः। अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यक्षेययेतयोरेकं तन्मे ब्रूहि सुनिश्चितं। श्रीभगवानुवाच संन्यासं कर्मयोगस्य निःश्रेयसकरावुभौ तयोस्तु कर्म संन्यासा कर्मयोगो विशिष्यते। नेयस नित्यसंन्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। सांख्ययोगो पृथक् बालाः प्रवदन्ति न पण्डिताः एकमभ्यासितः सम्यक् उभयोर्विन्दते फलम्। यः सांख्यै प्राप्यते स्थानं तत् योगैरभिगम्यते। एकं सांख्यं च योगं च यः पश्यति स पश्यति। संन्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित्। पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विष्णुजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त हि विधारयन्। ब्रह्मण्यादाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपद्मविभाम्बसा। कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये। युक्तकर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकी। अयुक्तकामकारेण फले सप्तो निबध्यते। सर्वकर्माणि मनसा संन्यस्यास्ते सुखं वशी। नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः। न कर्मफलसंयोगं प्रभावस्तु प्रवर्त्यते। नादते कस्यचित् पापं न चैव सिद्धं विभुः। अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः। ज्ञानेन नु तदज्ञानं येषां नाशिरमात्मनः। येषां नाविद्यवज्ञानं प्रकाशयति तत्परं। तद्बुद्धयस्तदात्मानः तन्निष्ठा तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूर्तकल्मषाः। विद्या विनय संपन्ने ब्राह्मणे कविहस्तिनि सुनिसैव स्वपाके स पंडिता समदर्शिनः। इहैव तैर्जितः सर्गो येषां साम्ये स्थितं मनः। निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः। न प्रकृतेः प्रियं प्राप्य नोद्विजेत् प्राप्य सात् प्रियं। स्थिरबुद्धिरसम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः। बाह्यस्पर्शे स्वशब्दात्मा विन्दत्यात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते। एहि संस्पर्शजा भोहाः दुःखयोनय एव ते। आद्यन्तवन्त कौन्तेय न तेषु रमते बुधाः। शक्नोति हैव यः सोढुं प्राक् शरीरविमोक्षणात्। कामक्रोधोपगं देहं स युक्तः स सुखी नरः। योऽन्तः सुखोऽन्तरारामः
यतान्तज्योतिदेवयः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधि गच्छति लभन्ते ब्रह्मनिर्वाणं ऋषय कृषिणकल्मषाः छिन्नद्वैता यदात्मानः सर्वभूतहिते रताः कामक्रोधवियुक्तानां यदीनां यतचेतसात् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वान् बहिर्बाह्यान् चक्षुषैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यदेन्द्रियमनोबुद्धिः मुनिर्मोक्षपरायणः विगते चापयक्रोधाः यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुकृतं सर्वभूतानां यज्ञात्वा मां शान्तिमृक्षति। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः। हरि ओम्। श्रीकृष्णार्पणमस्तु। हरि ओम्।